ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। त्वादृंशस्तबकः विदधातु सम्पदं मे सकलजगन्नाथनयनहारिज्योत्स्नः शीतोऽन्धकारहारी हासशशी कश्चिदङ्करहितो मातुः करुणारसार्द्रहृदया हृदयान्तरनिर्यदच्छवीचिस्मेरा प्रमथेश्वर प्रियतमा पादप्रेष्यस्य भवतु कल्याणाय कारणकार्यविभेदाद् रूपद्वितयं तवाम्बयदृशि प्रोक्तम् तत्रैकं भर्तुमिदं विहर्तुमन्यत्तु भूतभर्तुर्ललने श्रोतुं स्तोत्रविशेषं भक्तविशेषं च बोध्युमयमीदृगिति दातुं च वाञ्छितार्थं तव मातश्चन्द्रलोकरूपं भवति कीशकिशोरन्यायात् कारणरूपं तवाम्बयोगी धत्ते। ओतु किशोरन्यायात् भक्तं परिपासि कार्यरूपेण त्वं दृढधारणान चेत् वच्यवते योगी महेशनयनज्योत्स्ने नायं ममेति भावस्तव यदि सद्यः सवित्रिभक्तं त्यजसि शिथिलधृतिर्योगी स्याद् बाह्यैर्विषयैर्नितान्तमाकृष्टो यः स्वीयमतिर्लुप्यति ते भक्तेर्हन्ता प्रसारकलुषे मातः साहङ्कृतिर्न भक्तिः स बाह्यविषया धृतिर्न सर्वेश्वरिते अविजानन्तावेतद्भक्तो योगी च नैव सिद्धौ स्याताम् व्यक्तित्वादपि यस्य प्रियं त्वदीयं सवित्रिपादाम्भोजम् सोऽद्भुतशक्तिर्भक्तो भगवति किं किं करोति नास्मिन् जगति व्यक्तित्वलोभविवशे सिद्धः कामोऽपि भवति समवच्छिन्नः प्राप्तोऽपि सलिलराशिं सलिलानि घटः कियन्ति सङ्गृह्णीयात् जीवन्नेव नरो यः सायुज्यं ते प्रयाति शम्भोः प्रमदे सर्वे कामास्तस्य प्रयान्ति वशमाशु वीतविविधभ्रान्तेः व्यक्तित्वं तुभ्यमिदं मनीषया मे प्रदत्तमधिकारण्या बहुकालभोगबलतो विवदति देहो मदम्ब किं करवाणि स्थूलेन वर्ष्मणा सह सूक्ष्माकलहं मतिर्न कर्तुं शक्ता सुतरां बलवति मातर्बलात् गृहाणः स्वयं त्वमस्मात् स्वीयम् सर्वेषां हृदि यस्मात् त्वमसि प्राणात्मिकाम्बहेतोस्तस्मात् अखिलप्राण्याराधनमाराधन निर्विशेषमगपुत्रि तव जुह्वति केऽपि कृशानौ तस्मात् प्राप्तिस्तवेति सम्पश्यन्तः। अपरे प्राणिषु जुह्वति साक्षात् प्राणात्मिकासितेष्वन्तरिति। प्राणिष्वपि यः प्राणं भूतादिमनादिमात्मनि स्थितमनघम् सततमुपास्ते योगी तस्मिन् होमेन तेऽम्ब तृप्तिः सुलभा। आत्मनि योऽम्ब श्रेष्ठे प्राणे प्राणाञ्जुहोति दहराभिमुखः त्वद्रूपे हतपापे तेन जितं सकलमीश चित्तारामे। उपसंहृतमखिलेभ्यो विषयेभ्यो निर्निमेषमन्तःकृष्टम् हृदि दृढपदेन चक्षुस्त्वद्रूपे हूयते मदम्ब प्राणे। अन्तःस्वरं निगूढं श्रेष्ठप्राणस्य देवि तव भागस्य शृण्वदिव प्रणवाख्यं श्रवणं तत्रैव भवति जगदम्बहुतम्। सर्वेषां मन्त्राणां स्तोत्राणां चेष चित्तनाथे प्रकृतौ गूढं सदा स्वरन्त्यां प्राणन्त्यां त्वयि जुहोति मौनी वाचम्। देहे स्खलति मनश्चेत् विषयेषु हुतं दधाति विषयात्मत्वम्। आवृत्तं यदि देहात् सूक्ष्मायां त्वयि हुतं त्वदाकृति भवति। त्वग्रसनघ्राणानामनुभूतिः प्राणशक्तिसात्कुर्वाणः कन्नार्पयते भोगं भगवति ते सर्वलोकपार्थिववनिते। गच्छन् कुर्वन् विसृजन् रममाणाश्चाम्ब सकललोकाधीशे यः केवलां क्रियामपि चिन्तयते तेन नित्ययज्ञः क्रियते। सर्वेषामग्नीनां प्राणाग्निस्तव विभूतिरुक्तश्रेष्ठः तस्मिन् हुतं तु सुहुतं द्रव्याणि धियः क्रियाश्च मन्त्रः प्रणवः। आर्यागीतीनामयमधरीकृतमधुसुदादिमाधुर्यरसः वर्गो गणपतिवदनान्निष्क्रान्तो भवतु शर्वसुदृशः प्रीत्यै। हरिः ओम्।